Hari Om Namaste. Let us chant Srimad Bhagavad Gita, third chapter, Karma Yoga, shlokas 25 and 26. सक्ताः कर्मण्य विद्वांसः यथा कुर्वन्ति भारत कुर्याद् विद्वांस तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदं जनयेद् अज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन्. सक्ताः कर्मण्य विद्वांसः, सक्ताः कर्मण्य विद्वांसः यथा कुर्वन्ति भारत, यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा सक्तः, कुर्याद् विद्वांस्तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहम्, चिकीर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदं जनयेद्, न बुद्धिभेदं जनयेद् अज्ञानां कर्मसङ्गिनाम्, अज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि, जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन्, विद्वान् युक्तः समाचरन्. हरिः ओम्.